ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टुयमानोऽप्यगुणो विभुर्विजयते पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र सर्वादौ वयम् अण्कर्मणि च इति सूत्रं पठितवन्तः। यद्यपि विगतपाठे एव अस्य आरम्भः जातः, परन्तु विशिष्य तत्र गतपाठे अस्य सूत्रस्य अर्थविचारः अपि च कथम् इदं कर्मण्यण् इत्येतस्य प्रतिप्रसवः भवति इति तत्र उक्तं। कर्मण्युपपदे क्रियार्थायां क्रियायां च अण् स्यात् इति सूत्रस्य अर्थः दृष्टः। मूलः अपवादः अयम् इति च तत्र उक्तम्। अतः काण्डलावः व्रजति इति पठितं। परत्वाद् अयं कादीन् बाधते, कादीनपि परत्वाद् बाधते, कम्बलादयो व्रजति इति तत्र उदाहरणं पठितं। तदनन्तरं पादरुजपिशस्पृशो घञ् इति अग्रिमं सूत्रं पठितं। तत्र उक्तं भविष्यतीति निवृत्तम्। अतः पदादिभ्यः एभ्यः घञ् इति प्रत्ययः भवति। पद्यते असौ पादः, रुजतीति रोगः, विशतीति वेषः, स्पृशतीति स्पर्शः, कर्तरिघञ्यत्र दृष्टः। ततः सृस्थिरे इति सूत्रं पठितं। सृ इति लुप्तविभक्तिकम् अथवा लुप्तप्रथमाकं तत्र उक्तं। स्थिरे कर्तरि सर्तेः घञ् स्यात् इति तत्र सूत्रस्य अर्थः दृष्टः। सरति कालान्तरमिति सारः इति पठितं। ततः अग्रे वार्तिकम् एकं तत्र पठितं। व्याधिमत्स्यबलेषु चेति वाच्यम् इति अतिसारः। उपसर्गस्य घञ्यमनुष्ये बहुलमित्यनेन तत्र दीर्घः भवति। अपि च अन्तर्भावितण्यर्थः अत्र सरतिः भवति इत्युक्तं। ततश्च रुधिरादिकम् अतिशयेन सारयति इति अर्थः उक्तः अतिसारः इत्येतस्य। विसारो मत्स्यः, सारो बले दृढांशे च इति तत्र उदाहरणानि इमानि पठितानि। ततः भावे इति सूत्रं पठितं। सिद्धावस्थापन्ने धात्वर्थे वाच्ये धातोर्घञ् स्यात् इति तत्र अर्थः दृष्टः। भावः नाम कः इत्यपि चर्चा विस्तरेण व्याख्यायामपि कृता। भावः नाम क्रिया इति च तत्र संक्षेपेण ज्ञातं सरलतया च। पाकः, पाकौ, पाकाः इत्यादीनि उदाहरणानि तत्र दृष्टानि। ततः स्फुरति स्फुलत्योर्घञ् इति षष्ठं सूत्रं पठितम्। अनयोः एचः आत्वं स्यात् घञ् इति अर्थः दृष्टः। स्फारः, स्फालः इति उदाहरणद्वयं साधितम्। परिहारः इत्यत्र उपसर्गस्य घञ्यमनुष्ये बहुलमित्यनेन उपसर्गस्य दीर्घः दृष्टः। घञ् तु भावे इत्यनेन एव। ततः इकः काशे उत्तरपदे इगन्तस्यैव प्रादेर्दीर्घः स्यात्। नीकाशः, अनूकाशः, इकः किं प्रकाशः। ततः उक्तं शमः इत्यत्र नोदात्तोपदेशस्य मान्तस्यानाचमेः इति वृद्धिर्न भवति, अतः शमः इति भवति।
आचमादेः तु आचामः नाम आचमादेः घञः आचमादेः घञः नाम आङ्पूर्वकात् चमधातोः घञः परतः तु वृद्धिः भवति एव आचामः कामः वामः विश्राम इति तु अपाणिनीयम् इत्युक्तम् उदात्तोपदेशत्वाभावात् इति अतः तत्र विश्रम इत्येव प्रयोक्तव्यम् इत्यपि अस्माभिः विचारः कृतः। तदनन्तरम् अकर्तरिचकारके समुज्ञायाम् इति अग्रिमं सूत्रं पठितम्। तत्र कर्तृभिन्ने कारके घञ् स्यात् धातोः घञ् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। अस्य सूत्रस्य उदाहरणं तु इतोपि द्रष्टव्यं वर्तते। ततः पूर्वं नलोपविधायकम् एकं सूत्रम् अस्माभिः पठनीयं वर्तते। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। इगन्तस्यैवेति दीर्घः स्यादिति घञ् शेषः आचाम इति अनाचमेः इति पर्युदासान्नवृद्धिनिषेध इति भावः अपाणिनीयमिति नोदात्तोपदेशस्य इति निषेधादिति भावः। नाम तेन वृद्धिनिषेधः प्रवर्तते तत्र विश्रम इत्यत्र। अतः उदात्तोपदेशत्वं तस्य अस्ति इति भावः। मया विपरीतमुक्तम् अधुना किञ्चित् पूर्वं। तथा न उदात्तोपदेशत्वम् अस्ति इति कृत्वैव नोदात्तोपदेशस्य मान्तस्य अनाचमेः इति वृद्धिनिषेधः प्रवर्तेत। विश्रम इत्येव स्यात्। अकर्तरि कारके इति प्रत्ययार्थनिर्देशः न तु उपपदं व्याख्यानात् संज्ञाशब्देन रूढिर्विवक्षिता तेन राग इति वक्ष्यमाणम् उदाहरणं सङ्गच्छते इति तत्र अस्माभिः पठितम्। एतावत्पर्यन्तः व्याख्याभागः पठितः। अयम् अस्मत्क्रमे तृतीयः पाठः उत्तरकृतन्तप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे उत्तरकृतन्तप्रकरणस्य चतुर्थः पाठः तत्र आरब्धः भवति। तत्र इदानीम् अग्रिमं सूत्रं पठनीयं वर्तते। व्याख्याता इङ्गितं करोति घञ् इति कथयति। मूलं यदि वयं पश्यामः तर्हि तत्र अग्रे सूत्रं भवति घञ् च भावकरणयोः इति। तत्र घञ् इति सप्तम्यन्तं भवति, च इति अव्ययं भवति, भावकरणयोः इति सप्तम्यन्तं भवति। भावश्च करणञ्च भावकरणे तयोः भावकरणयोः इति। सम्यक्। प्रकृते रञ्जेश्च तदेव व्याख्याता कथयति। अनिदिताम् इति नलोपप्रकरणे रञ्जेश्च इत्युत्तरम् इदं सूत्रम्। एवं खलु तृतीयाध्याये नैव, तृतीयाध्याये नास्ति भो, षष्ठाध्याये अस्ति इदम्। अतः अत्र मम पुस्तके सङ्ख्यालेखनदोषः जातः अस्ति। एवं खलु। ततः कथयति अग्रे तदाह नाम तद् रञ्जेः इति अनुवर्तते इति भावः। अपि च अनिदितां हलुपतः लोपः इति इत्यतः लोपः इति च। एवं खलु। तथा न तत्र तु लोप इति पदमेव नास्ति। श्नान्नलोपः इत्यतः लोपः इत्यनुवर्तते। अतः तदाह रञ्जेर्नलोपः स्यादिति मूले द्रष्टव्यः सूत्रार्थः। रञ्जेर्नलोपः स्यात्। सूत्रे शेषपूर्णमिदं रञ्ज इति धातोः
भावे अथवा करणे विहितः यः घञ् एवं किल तस्मिन् घञ् परतः धातोः नकारस्य लोपः भवति इति भावः। तर्हि रज् घञ् रज् अ रा रा तत्र अतोपधायः इति न लोपानन्तरं प्रवर्तते। राज अ चजोः कुघिण्यतोः व्याख्यातः कथ्यते इति जस्य गः कुत्वमादौ करोति न लोपे कृते उपधा वृद्धिः ततः उपधा वृद्धिः इति भावः। रञ्जनक्रिया इत्यर्थः एवं खलु। तर्हि भावे इत्यनेन घञ् यत्र भावार्थः विवक्षितः वर्तते। अन्यथा अकर्तरिचकारके संज्ञायाम् इत्यनेन कर्तृभिन्ने करणे घञ् तदेव कथ्यते। रञ्जनक्रिये इत्यर्थः रञ्जनद्रव्यं वा नाम रञ्जनद्रव्यम् इति यदि कुर्मः तदा इति अर्थं यदि कुर्मः तदा तत्र घञ् प्रत्ययः करणे अर्थे अवगन्तव्यः इति भावः। सम्यक् इति कश्चन विशेषः अत्र दृष्टः। मूले कथयति अनयोः किं नाम भावकरणयोः किं रज्यति अस्मिन् रङ्गः इत्यस्ति। अत्र अधिकरणे घञ् अस्ति एवं खलु। तद् प्रसङ्गानुरोधेन भवति न वा। रज्यति अस्मिन् इति रङ्गः एवं किल। यतः प्रकृते भावे घञ् नास्ति न चास्ति तत्र करणार्थे। यः च यौ च अर्थौ न लोपविधायकाय सूत्राय अपेक्षितौ भवतः तौ तत्र न स्तः। अतः प्रकृते अधिकरणे घञ् अस्ति इति कृत्वा न लोपः न भवति। चजोः कुघिण्यतोः इति भवति ततः नकारस्य अनुस्वारस्य परसवर्णत्वात् ङकारः भवति रङ्गः इति प्रयोगः तत्र सिद्ध्यति। रज्यति अस्मिन् रङ्गः भवतु। एषः विषयः स्पष्ट एव इति कृत्वा व्याख्यात्रा तत्र न किमपि उक्तम्। अग्रे प्रास्यते इति प्रासः इति कथयति। प्रपूर्वकात् असुक्षेपणे इत्यस्मात् अकर्तृचकारके संज्ञायाम् इति करणे घञ् प्रास इति रूपमित्यर्थः। सम्यक् करणे घञ् करणार्थकः घञ् एषः। अग्रे कथयति प्रास्यन्ते क्षिप्यन्ते शत्रवः अनेन इति प्रासः आयुधविशेषः। करणे घञ् कथं भवति इति प्रायिकमिति मूले संज्ञायाम् इति प्रायिकम् अकर्तृचकारके संज्ञायाम् इति नाम संज्ञायाम् एव भवति इति नास्ति। क्वचित् असंज्ञायामपि भवति नाम इदं प्रायिकं वर्तते। स्पष्टमिदं भाष्ये इदं स्पष्टं वर्तते। ततश्च कथयति असंज्ञायामपि क्वचिदयं घञ् भवति इति भावः। तदाह को भवतीति मूले को भवता लाभो लब्धः को भवतीति लाभ इति भावे घञ् लाभ इत्यत्र भावे घञ् कः लाभः हिरण्यादिप्राप्तिरूपः लब्धः सम्पन्नः इत्यर्थः। भवता इत्यस्य लब्ध इत्यत्र अन्वयात् न लोकाव्यनिष्ठाकृतसृणाम् इति षष्ठी निर्देशः। एवं खलु। परन्तु किं कथयति व्याख्याता को भवता लाभः लब्धः इति खलु। भावे घञ् इति यदि कथयति तर्हि भावे घञ् इति कथनं युज्येत वा
भावे घञ् इति घञ् चेत् तर्हि सः घञ् तु भावे इत्यनेनैव खलु सिद्धः स्यात्। लाभः अत्र कर्मरूपः अस्ति वा इति मम भाति। यतः व्याख्यात्रा उक्तया रीत्या तु भावे घञ् चेत् भावे इत्यनेनैव सूत्रेण भवेत् खलु, पाक इत्यादिषु यथा तद्वत्। तर्हि प्रकृते अनेन असंज्ञायाम् इति नाम संज्ञायाम् इति प्रायिकमिति कृत्वा लाभः इति उदाहरणम् एतेनैव सूत्रेण साधनीयम् इति विशिष्य प्रयोजनं नावगम्यते खलु, भावे इत्यनेनैव सिद्धे सति। को भवता लाभः लब्धः? अत्र लाभः इत्यत्र कर्मार्थे घञ् वा इति द्रष्टव्यम्। यद्यपि पार्थक्येन लाभः इत्येतस्य भावे घञन्तत्वात् पुनः वाक्यसंस्कारपक्षे भावघञन्तः अयं शब्दः कर्मभूतः सम्पद्यते, तदपि सत्यम्। परन्तु प्रायिकमित्युक्त्वा एतादृशस्य उदाहरणस्य सिद्धिः भावे घञन्तत्वेन उच्यते यदि, तर्हि प्रायिकमिति वचनस्य अपेक्षा का इति मम जिज्ञासा जायते। तत्त्वबोधिन्यामत्र किमपि न दृश्यते। अतः अयमंशः इतोपि उद्ग्रन्थे मनोरमाशेखरादिषु चिन्त्यः इति मम भाति। अस्तु, तर्हि अग्रे गच्छामः। अनुवर्तते इति मूले पश्यन्तु। इत उत्तरं भावे अकर्तरिकारके इति कृत्यरुडो बहुलम् इति यावत् द्वयमप्यनुवर्तते इति। एवं किल? भावे इति सूत्रम् अकर्तरिकारके इति कृत्यरुडो बहुलम् इति यावत् अग्रे सूत्रमस्ति खलु, अष्टाध्याय्याः क्रमे कृत्यरुडो बहुलं तावत् पर्यन्तम् एतदनुवर्तते। कथयति अत्र व्याख्यानमेव शरणं स्यन्दुप्रसरवणे इत्यस्मात् अत्र व्याख्यानमेव शरणम् इत्यतः अनन्तरं पूर्णविरामः अत्र स्थापनीयः। तथा एव अग्रिमविषयं पश्यामः। अग्रिमं सूत्रं पठिष्यते, ततः पूर्वं कथयति व्याख्याता स्यन्दुप्रस्रवणे इति कश्चन धातुः। लक्ष्यम् अस्ति स्यदः इति। अस्तु, कथयति इत्यस्मात् अकर्तृचकारकसंज्ञायाम् इति घञ् ङत्वाभावात् अनितां हलोपतः क्ङिति इति नलोपः प्राप्तः। सम्यक्। तत्र स्यन्दश्च इत्युक्तौ यद्यपि नलोपः सिद्ध्यति, स्यन्देश्च इत्युक्तौ यद्यपि नलोपः सिद्ध्यति, किं कथयति मूले? इतः पूर्वं किम् उक्तं? नलोपः प्राप्तः इति न, नलोपः न प्राप्तः इति, नलोपश्चापेक्षितः। सम्यक्। कथयति तत्र स्यन्देश्च इत्युक्तौ यद्यपि नलोपः सिद्ध्यति, तथापि कृते नलोपे उपधः वृद्धिः स्यात्। तत्र नलोपम् उपधः वृद्धिभावं च प्रापयितुम् आह स्यदो जवे इत्यस्ति। एवं खलु? तत्र निपातनम् अस्ति वस्तुतः। अत्र नलोपस्य वृद्धेः अभावस्य च निपातनम् इदं भवति। स्यदः इति प्रथमान्तं भवति, जवे इति सप्तम्यन्तं भवति। जवः नाम वेगः। एवं खलु? तर्हि कथयति व्याख्याता स्यदो वेग इति मूले पश्यन्तु। स्यन्देर्घञ् नलोपः वृद्धिभावश्च निपात्यते इति खलु? ततः कथयति वेगे रूढोऽयं, स्यद इति शब्दः वेगे रूढः। एवं खलु? अतः स्यदः वेगः इति। अन्यत्र स्यन्दः प्रस्रवणे इत्यर्थः। प्रस्रवणार्थः यत्र धातोः साक्षात् स्वीक्रियमाणः वर्तते, तत्र
तत्र तु नकारः तथैव तिष्ठति स्यन्दः एवं खलु इति अयं कश्चन विशेषः अत्र भवति। अग्रिमं सूत्रमधुना पठामः। व्याख्याता इङ्गितं करोति अवोदैधौध्म। मूले सूत्रं पश्यामश्चेत् अवोदैधौध्मप्रश्रथहिमश्रथाः इति भवति। प्रथमाविभक्तेः बहुवचनान्तम् एकमेव पदमत्र सूत्रे भवति। अवोदश्च एधश्च ओद्यश्च प्रश्रथश्च हिमश्रथश्च येषाम् इतरेतरयोगद्वन्द्वः भवति। तदेव व्याख्याता कथयन्नेव अस्ति। अबोध इति न दृश्यते, अवोद इति दृश्यते सूत्रे। अवोद एध ओद्म प्रश्रथ हिमश्रथ येषां द्वन्द्वः अवोद इति। अवोदः अवक्लेदनम् इत्युक्तं खलु मूले। नाम आर्द्रीभवनम् अथवा आर्द्रता कथयति। घञ् नलोपः निपात्यते नवः। उन्दीक्लेदने इति धातुः भवति अत्र। अव उपसर्गपूर्वकात् उन्द धातोः घञ् नलोपः निपात्यते। अव उद् अ गुणः अवोद तदेव कृते नलोपे आदुगुणः लघुपदगुणस्तु न भवति निपातनादेव एवं खलु। अन्यथा लघुपदगुणे सति अव ओद अ पुनः अव इत्यत्र यः अकारः ओद इत्यत्र च यः ओकारः लघुपदगुणानन्तरं लब्धः तयोः वृद्धिः स्यात्। अवौद् इति स्यात्। अपेक्षितं तु किम् अस्ति अवोदः इत्येव। परन्तु नैव निपातनात् इति न कथयति। लघुपदगुणस्तु न धातुलोपे इति निषेधः। न धातुलोप आर्धधातुके एवं खलु। तच्च पूर्वं पठितमेव। धात्वञ्च लोपनिमित्ते धातोः गुणवृद्धिः न स्तः इति खलु उच्यते। एवमस्ति। एध इति अस्ति खलु अग्रिमः शब्दः। एध इन्धनं कथयति। इन्धी दीप्तौ इत्यस्मात् घञ्-लोपः एवं खलु। तर्हि तत्र भावे वा अकर्तृजकारके संज्ञायां वा घञ् प्रत्यये परतः न लोपः भवति। अतः इध् कथयति न धातुलोपार्धातु इति निषेधं बाधित्वा गुणश्च निपात्यते। गुणनिषेधः प्राप्तः परन्तु निपातना तत्र साध्यते। एध इति सिद्ध्यति। एध इन्धनं तर्हि पुल्लिङ्गे अत्र एधशब्दः उक्तः वर्तते। एधस् इति एध एधसि एधांसि इति तदपि पृथक् वर्तते एकं पदम् एवं खलु। अग्रिमः शब्दः ओद्म। मूले उक्तं खलु ओद्म उन्दनम् इति ओद्म इति भवति। तर्हि तद् अवोदः उन्दनम् अवोदः ओद्म अनयोः समानः एव अर्थः। कथयति उन्देः औणादिके मन् प्रत्यये मनिन् इति भवति खलु तस्य मन् इति अवशिष्यते। नलोपः गुणश्च निपात्यते। तर्हि अत्र घञः प्रसङ्गः नास्ति। उन्द् मन् नलोपः उद्मन् उद्मन् इति जायते। तर्हि किमुक्तं मन् प्रत्यये नलोपः गुणश्च नलोपः भवति ततः गुणः भवति। ओद्म एवं खलु। नैव मन् इत्येव प्रत्ययः अस्ति। मनिन् इति नास्ति। स च नित् म इत्येव विशिष्यते। तथा चेत् ओद्मः ओद्मौ ओद्मः इत्यादीनि रूपाणि तत्र भवन्ति। सम्यक्। अत्र घञः प्रसङ्गः न दृश्यते ओद्म इति शब्दे। अस्तु।
प्रश्रथ इति अस्ति खलु अग्रे, तत्र कथयति श्रन्थेरिति, मूले पश्यन्तु, श्रन्थेर्नलोपः वृद्ध्यभावश्च कथयति व्याख्यातः। प्रपूर्वकस्य हिमपूर्वकस्य, न शब्दद्वयविषयेपि कथयति, प्रपूर्वस्य हिमपूर्वस्य च घञ्ति शेषः। तर्हि प्रश्रन्थ नलोपः वृद्ध्यभावश्च, न घञि परतः ओदः वृद्धिर्न भवति, अतः प्रश्रथ हिमश्रथ इति रूपद्वयं साध्यते। एवं खलु, प्रश्रथः हिमश्रथः। अर्थः तु द्रष्टव्यः, प्रतिहर्षे मोक्षे वा इत्यादिषु अर्थेषु दृश्यते अयं धातुः। अस्तु, कोशः द्रष्टव्यः। एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। परिमाणाख्यायां मूले सूत्रं पश्यामः, न व्याख्याता एतावदेव इङ्गितं कुर्वन् अस्ति। मूले सूत्रं पश्यामश्चेत् तत्र परिमाणाख्यायां सर्वेभ्यः इति अस्ति सूत्रम्। तत्र भावेति 18 सूत्रम् अत्र अस्मिन् पादे, 19 अकर्तरिचकारके संज्ञायां 20 इदं सूत्रं वर्तते, परिमाणाख्यायां सर्वेभ्यः। ततः पूर्वं पदरुजविषस्पृशो घञि इत्यपि घञिविधायकं सूत्रम् अस्माभिः पठितं। सम्यक्, अस्तु। तर्हि परिमाणस्य आख्या परिमाणाख्या, एवं खलु, तस्यां परिमाणाख्यायां सर्वेभ्यः, सर्वेभ्यः इति तत्र पञ्चमी विभक्तेः बहुवचनान्तं भवति। अकर्तरिचकारके संज्ञायाम् इत्यतः कर्तरिचकारके इति भावे इति च अनुवर्तते। धातोः प्रत्ययः परश्च, एते चापि अधिकाराः तु सन्ति एव। घञ् मूले उक्तं खलु, व्याख्याता कथयन् शेषपूर्णम्। अग्रे कथयति सर्वेभ्यः धातुभ्यः अकर्तरिकारके वाच्ये घञ् स्यात्। प्रत्ययार्थस्य परिच्छेदे गम्ये इत्यर्थः। प्रत्ययार्थेन यद् बुध्यते तस्य परिच्छेदकत्वं गम्यमानं स्यात्। कथयति ननु अकर्तरिचकारके इत्येव सिद्धे, किमर्थमिदमित्यतः अजपोरिति, अजपोर्बाधनार्थमिदम्। अचः अपः च बाधनाय इत्यर्थः। कथयति एरच् इत्यनेन अच् विधीयते, ऋदोरप् इति वक्ष्यमाणयोः बाधनार्थमित्यर्थः। एतत् सूत्रद्वयमपि अग्रे वक्ष्यते। कथयति अकर्तरिच इति घञि तु ताभ्यां विशेषविहिताभ्यां बाध्यते सरूपत्वेन वा सरूपविधेः अप्रवृत्तेर्ति भावः इत्युच्यते। एतदर्थम् अस्य सूत्रस्य अपेक्षा वर्तते इति। अतः वस्तुतः अकर्तरिचकारके संज्ञायाम् इति विहितस्य घञः अयं प्रतिप्रसवः भवति। अणकर्मणि च इति कर्मण्यण् इत्यनेन विहितस्य अणः प्रतिप्रसवः भवति, तद्वत् अयमपि एवं खलु। एकस्तण्डुलनिचायः इति मूले एकस् इति किञ्चित् तत्र अव्यवहितम् अवगन्तव्यं, व्यवहितमेव जातं वर्तते। अस्तु, एकस्तण्डुलनिचाय इति अत्र निचाय इति रूपं साधनीयमस्ति वस्तुतः।
व्याख्याता कथयति निष्कृष्य नाम निचाय शब्दस्य अर्थं कथयति निष्कृष्य चीयते सन्धी क्रियते इति निचायः नाम निष्कृष्य अर्थात् निष्कास्य एकत्र यस्य सञ्चयविशेषः क्रियते तादृशः अयम् एकः तण्डुलनिचायः वर्तते इति तण्डुलस्य निचायः तण्डुलनिचायः व्याख्याता कथयति आं तर्हि प्रकृते रूपसिद्धिविषये पश्यामः निपूर्वकात् चीधातोः परिमाणाख्यायां सर्वेभ्यः एतेन घञ् प्रत्ययः भवति अपि च तत्र वृद्धिः तन्नाम तत्र ङित् परकत्वम् अस्ति खलु अतः अचोङणिति इत्यनेन वृद्धिः भवति इति भावः सम्यक् तत्र एकराशिरूपेण तण्डुलानां परिमाणविशेषस्य बोधः एतेन प्रयोगेन भवति इति भावः एवं खलु तद् कथयिष्यति व्याख्याता कथयति तण्डुलनिचायशब्दे ततः पूर्वं किम् उक्तवान् कर्मकारके वाच्ये एरच् इत्यस्य अपवादः घञ् सम्यक् अग्रे कथयति तण्डुलनिचायशब्दे विग्रहं दर्शयति तण्डुलानां निचायः निचायः नाम राशिः परिच्छिद्यते व्याख्याता कथयति तण्डुलानाम् इति निचायशब्दस्य विवरणं राशिरिति तण्डुलानां निचायः अर्थात् राशिः परिच्छिद्यते इति व्याख्यातारं पश्यन्तु परिच्छिद्यते इति तण्डुलावयवसङ्घातात्मकः राशिः एकत्वेन परिच्छिद्यते इत्यर्थः इति अस्ति अयम् एकः तण्डुलनिचायः वर्तते नाम एकः तण्डुलराशिविशेषः अत्र वर्तते सः कियान् वा स्यात् द्रोणद्वयं द्रोणत्रयम् अथवा एकः एव द्रोणः अतः आहत्य अत्र इदम् अवगन्तव्यं यत् प्रकृते परिमाणाख्या वर्तते इति भावः अस्तु एकम् उदाहरणम् अग्रिमम् उदाहरणं पश्यामः तत्र द्वौ शूर्पनिष्पावौ इति द्वौ शूर्पनिष्पावौ तत्र कथयति व्याख्याता निष्पूयते तुषापनयनेन तुषा नाम तृणादिकं भवति खलु शोध्यते इति निष्वापः तर्हि अत्रापि निस्पूर्वकात् पूधातोः घञ् भवति परिमाणाख्यायां सर्वेभ्यः इत्यनेन सम्यक् न वा तण्डुलादिराशिः ततः कर्मणि घञ् अकर्तृजकारकसंज्ञायाम् इत्यनेन अबपवादः केन रुदो रपु इत्यनेन अपयः प्राप्तः भवति तस्यायमपवादो भवति इति भावः एवं खलु शूर्पेण निष्वापः शूर्पनिष्वापः निष्वापः नाम तदेव शोधनक्रियाविशेषः नाम द्वौ शूर्पनिष्वापौ नाम इदानीं द्विशूर्पपरिमितस्य धान्यविशेषस्य अथवा तण्डुलादिकस्य निष्वापः अत्र वर्तते परिमाणाख्यायां तत्र वर्तते परिमाणाख्या तत्र वर्तते इति कथयति शूर्पेण निष्वापः शूर्पनिष्वापः कर्तृकरणे कृता बहुलं समासः नाम तेन समासः भवति द्वित्वं तु शूर्पद्वारा निष्वापे अन्वेति अतः शूर्पद्वित्वम् आर्थिकं न तु
शाब्दम् इति एकवचनं निर्बाधम्, एकवचनं निर्बाधम् इत्यस्ति, परन्तु तत्र केनापि किमपि योजितं दृश्यते। एकवचनं शूर्पे निर्बाधम् इति कथयति। पुनः पठामः। किमुक्तवान्? शूर्पेण निष्वापः, शूर्पनिष्वापः कर्तृकरणकृता बहुलमिति समासः। द्वित्वं तु शूर्पद्वारा निष्वापे अन्वेति। अस्तु, अतः शूर्पद्वित्वम् आर्थिकं। द्वौ शूर्पनिष्वापौ, न तु शाब्दम् इति एकवचनं शूर्पे निर्बाधं, नाम एकवचनं शूर्पे निर्बाधं भवति। क्व विग्रहवेलायाम् इति भावः। शूर्पेण निष्वापः, शूर्पनिष्वापः इति भावः। नाम तत्र पश्यन्तु, अभिप्रायं कथयामि प्रत्यं। निष्वापः तु केनचन एकेनैव शूर्पेण खलु क्रियते, परन्तु परिमाणाख्यां यदा कुर्मः तदा द्विशूर्पपरिमितं यत् तण्डुलं, यः तण्डुलः अथवा यावत् धान्यं, तस्य निष्वापः अत्र वर्तते इति। तादृशपरिमाणाख्यायां गम्यमानायां निष्पूर्वकात् पूधातोः प्रकृते घञि सति निष्पावः, क्षन्तव्यं, निष्वाप इति कथयन् अस्मि। निष्पावः इति भवति। आरम्भादेव निष्वाप इति कथयन् अस्मि, परिष्कुर्वन्तु कृपया, मां क्षाम्यन्तु च। निष्पावः इति, अतः निष्पू घञि, अचुन्यणिति वृद्धिः, निष्पौ सकारस्य विसर्ग, विसर्गस्य षत्वं भवति। निष्पाव इति रूपं तत्र सिद्धं भवति। सम्यक्। इति अत्रत्यः अभिप्रायः। तदाह शूर्पेण इति मूले पश्यन्तु, शूर्पेण निष्वापौ इति अस्ति। अग्रे उदाहरणं भवति, द्वौ कारौ। कार्यते विक्षिप्यते इति कारः धान्यादिराशिः। कर्मणि घञि अबपवादः, अपवादः अयं वर्तते। तदेव ऋदोरपि इत्यनेन अप् प्राप्तः भवति, तस्य अयम् अपवादः भवति। कथयति अत्र विक्षिप्यमाणः धान्यादिः परिच्छिद्यते वा न वा? परिमाणाख्या अत्र वर्तते इति भावः। तदेव अत्र कृविक्षेपे इति धातुः ग्राह्यः इति चिन्तयामि, तस्मात् घञि। अतः एव विक्षिप्यमाणः धान्यादिः यः वर्तते तस्य परिच्छेदः अत्र क्रियते। तर्हि किमुक्तवान्? कर्मणि घञि अत्र वर्तते। तर्हि तत्र परिमाणविशेष विवक्षयैव अत्र एषः घञि विधीयते इति भावः। नाम इमौ अत्र द्वौ कारौ स्तः, अतः तत्र मूलेपि उक्तमेव, अत्र विक्षिप्यमाणः धान्यादिराशिः परिच्छिद्यते इति भावः। एवं खलु व्याख्याता अपि कथयन् अस्ति, अत्र कथयति अत्र विक्षिप्यमाण इति न च धातोः इति अधिकारादेव धातुमात्रात् सिद्धे सर्वं व्यर्थमिति शङ्क्यम्। क्षन्तव्यं, सर्वग्रहणं व्यर्थमिति शङ्क्यं। क्व परिमाणाख्यायां सर्वेभ्यः इति, सर्वेभ्यः इत्यत्र सर्वग्रहणं व्यर्थमिति न शङ्कनीयं। कुतः? प्रकृत्याश्रयः एव अपवादः बाध्यते, न तु अर्थाश्रयः इत्येतदर्थत्वात्। प्रकृत्याश्रयः यः अपवादः यः वर्तते, कः? अग्रे एरचि ऋदोरपि इत्यादिः, सः एव बाध्यते, न तु अर्थाश्रयः इति एतदर्थत्वात्। अर्थाश्रयः तु अपवादः न बाध्यते इति भावः। तेनेह न एका तिरोच्छ्रुतिः उच्छ्रियते ऊर्ध्वीक्रियते इति उच्छ्रुतिः, ऊर्ध्वं कृतः राशिः कर्मणि स्त्रियां क्तिम् इति भवति।
कथयति स च अर्थाश्रयत्वात् प्रकृत्याश्रयत्वाभावात् न अनेन घया बाध्यते किन्तु एरच् रुदोरप् इति प्रकृत्याश्रयौ एव अजपौ बाध्येते इति भाष्ये स्पष्टं। भाष्यस्थः एषः विचारः अत्र कृतः वर्तते। अत एव तिरोच्छ्रुतिः इत्यत्र क्तिन्नेव भवति इति भावः। परिमाणाख्या तु वर्तते। उच्छ्रियते ऊर्ध्वी क्रियते इति उच्छ्रिति नैव परिमाणाख्या नास्ति। ऊर्ध्वी क्रियते इति उच्छ्रितिः, ऊर्ध्वं कृतः राशिः इति उच्यते। एवं खलु। अतः स्त्रियां तत्र क्तिन्नेव भवति इति भावः। अतः अर्थाश्रयः अपवादः न बाध्यते, परन्तु प्रकृत्याश्रयः एरच् अपि च रुदोरप् इत्यादिः एव बाध्यते इति भावः। अर्थाश्रयः क्तिन् इत्यादिः न बाध्यते इति अत्र विचारः अस्ति। यद्यपि सद्यः मूले अयं विचारः नास्ति, परन्तु अत्र अवधानं किञ्चित् कुर्मः, कदाचित् अग्रे प्रयोजनाय स्यादपि इदम्। एवं खलु। अतः आम्, अग्रे किं कथयति? अग्रे वार्तिकमत्र किञ्चन वर्तते, तत् पठामः। दारजाराविधि इति इङ्गितं करोति व्याख्याता। मूले वार्तिकं पश्यामश्चेत् दारजारौ कर्तॄणि लुक् च इति अस्ति। कथयति वार्तिकम् अर्थं कथयति। तत्र दारजारौ इति प्रथमा द्विवचनान्तं भवति, कर्तरि इति सप्तम्यन्तं भवति, णिलुक् इति प्रथमान्तं भवति, च इति च अव्ययं भवति। व्याख्याता वार्तिकार्थं कथयति। द्रुविदारणे द्रुवयोहानौ आभ्यां ण्यन्ताभ्यां कर्तृघञ्। एवं खलु। णिलोपं बाधित्वा णिलुक् च इत्यर्थः। लोपः नापेक्षितः, णिलुगेव अपेक्षितः, तस्य तु प्रयोजनमस्ति। दारयन्ति इति दाराः। अग्रे कथयति विदारयन्ति चित्तं विद्रावयन्ति दाराः भार्या इत्यर्थः। दाराः पुंसि च भूम्येव इत्यमरः। दारशब्दः पुल्लिङ्गे नित्यबहुवचनान्तः च भार्यार्थे प्रयुज्यते। घञ् णिलुक् तदेव दृ णिच् एवं खलु। ततः घञ् न वा। ततः णिलुक् भवति। व्याख्याता कथयति ण्याश्रयवृद्धौ निवृत्तायाम्। एवं पश्यन्तु, णिलुक् कृतः नाम णिचम् आश्रित्य आदौ वृद्धिः भवति। दृ इत्यत्र विद्यमानस्य ऋवर्णस्य आ रपरसति दार इ। एवं खलु। ततः दारी अपि च पक्षे भवति। दारी घञ् दारी अ। णिलुकि सति प्रत्ययलक्षणाभावे निमित्तापाये नैमित्तिकस्याप्यपायः। णिचः लुक् जातश्चेत् वृद्धिरपि न तिष्ठति, तत् कथयति व्याख्याता अग्रे। ण्या-श्रयवृद्धौ निवृत्तायां घयाश्रया वृद्धिः जायते। सम्यक्। तदाह दारयन्ति इति दारा इति जरयति नाशयति कुलमिति जारः। पश्यन्तु, जारशब्दस्य व्युत्पत्तिः। मूले दारयन्ति इति दारः इत्युक्तं, जरयति इति जारः इति च उच्यमानं वर्तते। जारयन्ति इति जाराः एवमपि क्वचित् पाठः वर्तते। उपपत्तिः इति च पाठः क्वचित् नापि अस्ति इति पादटिप्पणिकारः कथयति। अस्तु, व्याख्यातारं पश्यन्ति। जरयति नाशयति कुलमिति जारः जृधातुः णिन्तात् घञ् णिलुक्। णिलोपे सति तु नाम लोपः यदि स्यात् तर्हि तु तस्य परनिमित्तत्वेन अचः परस्मिन् पूर्वविभक्तिस्थानिवत्वात् घयाश्रया वृद्धिर्
न स्यात् इति। अणिलोपे सति तु तस्य परनिमित्तत्वेन अनिडादौ आर्धातुके परतः लोपः भवति इत्युच्यते खलु। अचः परस्मिन् इति स्थानिवत्वात् घयाश्रया वृद्धिः न स्यात्। अस्तु, घयाश्रया वृद्धिर्न स्यात् तर्हि तत्र लुप्तं णिचमाश्रित्यैव वृद्धिः भवितुमर्हति खलु। अस्तु, तदेव अग्रे कथ्यते। न च णिनिमित्ता एव वृद्धिः अस्तु इति वाच्यम्। अस्तु, अस्माकं शङ्का आगता एव। कुतः कथयति? क्नसुरञ्जोमन्ताश्च मित्वमितां ह्रस्वः इति णिनिमित्तकह्रस्वापत्तेः णिलुकि तु तस्य परनिमित्तकत्वाभावेन स्थानित्वाभावान् ह्रस्वप्रसङ्गः तदाह जरयति जारयति उपपतिः एवं क्षन्तव्यः मया उपपत्तिः इति परमादात् पूर्वमुक्तम् उपपतिः कथयति जारस्तूपपतिः समौ इत्यमरः इति। न कश्चन पतिः भवति वस्तुतः पूर्वमेव, परन्तु सति पत्यौ पुनः कश्चन येन सह रमते काचित् सः जारः इत्युच्यते, उपपतिः इति च उच्यते। जरयति नाशयति वा कुलम् इति जारः इत्युच्यते। अस्तु, नाशः एव खलु तेन। पतिः जानाति तयोः सम्बन्धं, तर्हि क्लेशः सर्वत्र गृहे च सर्वविधोऽपि क्लेशः जायते। अस्तु, तथा ऐतिह्ये दृश्यते बहुत्र इति एतद् वार्तिकगतः विशेषः भवति। अग्रे इदानीं सूत्रं पठनीयं वर्तते, घञ् प्रत्ययविधायकमेव। सूत्रं भवति इङश्च। इङः इति पञ्चम्यन्तं वर्तते, च इति अव्ययपदं वर्तते। घञ्ति शेषपूरणं मूले उक्तवान् खलु, घञ् एवं खलु। तत्र पदरुजविषस्पृशो घञ् इत्यतः न वर्तते। अकर्तरिकारके भावे धातोः प्रत्ययः परश्च एते च अन्ये अधिकाराः अत्र लभ्यन्त एव, एवं खलु। व्याख्याता कथयति इङ् अध्ययने नित्यमधिपूर्वः, अधिपूर्वकः एव अयं प्रयुज्यते इति वयं जानीमः, तिङन्तेषु असकृतपठितम् अस्ति। अस्मादकर्तरिकारके घञित्यर्थः। अकर्तरि चेति सिद्धेः आह अचोपवाद इति। अकर्तरि चकारके संज्ञायाम् इत्यनेनैव खलु साधयितुं शक्यते। किमर्थमिदम्? अचोपवाद एरचित्यस्यापवादित्यर्थः। एवं खलु। तर्हि अकर्तरिकारके एरचित्तेनेनापि घञ् प्राप्तः भवति इति स्पष्टः अस्ति विषयः। अग्रे इतोपि स्पष्टता भविष्यति। अग्रे उपेत्येति मूले पश्यन्तु। उपेत्यास्मादधीयते उपाध्याय। उपेत्यास्मादिति न स्यात् खलु। सम्यक् उपेत्य अस्मात् अधीयते उपाध्यायः इत्युच्यते। तर्हि अपादाने घञ् इति भावः। पश्यन्तु, व्याख्याता कथयति समीपं प्राप्य यस्मात् अधीयते सः उपाध्याय इति अपादाने घञ् इति भावः। आख्यातोपयोगे इति अपादानम् अस्मात् इत्यत्र तेन अत्र अपादानत्वं भवति, अपादाने च पञ्चमी भवति इति भावः। तर्हि उप इ घञ् नैव उप अधि इ घञ् उपाधि घञ् उपाधि
अचोन्यणिति उपाधै आयादेश उपाध्य आय उपाध्याय विभक्तिकार्ये कृते उपाध्यायः इति सिद्ध्यति। अग्रे वार्तिकमत्र पठ्यते। स्त्रीप्रत्ययविधायकं वार्तिकं वर्तते, परन्तु उपाध्यायशब्दप्रसङ्गः एतत् प्रकरणे वर्तते इति कृत्वा तद्वार्तिकम् अधुना अत्र उच्यमानं वर्तते। नाम उपाध्यायशब्दसम्बद्धं स्त्रीप्रत्ययविधायकं वार्तिकम् इति भावः। अपादाने इति मूले पश्यामः। अपादाने स्त्रियाम् उपसङ्ख्यानं तदन्ताच्च वाङीष्। अपादाने इति पञ्चम्यन्तं, स्त्रियाम् इति सप्तम्यन्तम्, उपसङ्ख्यानमिति प्रथमान्तं, तदन्तात् इति पञ्चम्यन्तं, च इति अव्ययं, वा इति अव्ययं, ङीष् इति। सः अन्ते अस्ति यस्य तत् तदन्तं, तस्मात् तदन्तात्। व्याख्याता कथयति। अपादानकारके वाच्ये स्त्रीत्वे गम्ये इङः घञः उपसङ्ख्यानमित्यर्थः। सम्यक्। घञः अपि विधायकमस्ति इदं वार्तिकं। तदन्ताच्च वाङीष् इति वार्तिकमिति। अपादाने स्त्रियाम् इति विहित घञन्तात् इत्यर्थः। एतेन एव यद् उच्यमानं वर्तते। अत्र पठितमेव वार्तिकं स्त्रीप्रत्ययाधिकारे या तु स्वयमेव अध्यापिका तत्र वा ङीष् इत्युपन्यस्तं मूले एवं खलु। अग्रे कथ्यते ननु अकर्तरिचकारके इत्येव सिद्धे किमर्थं घञः विधानम् इति चेत् न घञनुक्रमणम् अजपोर्विषये इति एरच रुदोरप् इत्यजपोरेव विषये अकर्तृचकारके इति घञ् विधिरिति भाष्यवचनात् स्त्रीत्वे गम्ये। स्त्रियाङ् तिन् इति तिन् विषये घञ् अप्राप्ते अपादाने स्त्रियाम् इति घञ् वचनात्। एवं खलु। नाम अतः अपेक्षा अस्य वचनस्य वर्तते। एवं खलु। तर्हि उपाध्यायेति उपाध्याया इति एकं वर्तते घञन्तात् तावन्तम्, उपाध्यायी इति घञन्तात् ङीषन्तम्। एवं खलु। कथयति उपेत्य अस्याः सकाशात् अधीयते इत्यर्थः। अतः तत्र उपाध्याया इति ङीषभावपक्षे, उपाध्यायी इति ङीषः पक्षे। सम्यक्। इति एतद्वार्तिकस्य आवश्यकता उदाहरणद्वयं च भवति। तिन् विषये घञ् भवतु इति तदर्थं प्रकृते इदम् आरब्धं वर्तते इति भावः। तत्सर्वं भाष्यमतं पुरस्कृत्य उक्तमेव। ततः अग्रे पुनः वार्तिकमस्ति। व्याख्याता इङ्गितं करोति श्रुवाय्विति। मूलं पश्यामश्चेत् श्रुवायुवर्णनिवृतेषु इति भवति। कथयति अविभक्तिक इति मूले पश्यन्तु। श्रु इति अविभक्तिको निर्देशः लुप्तपञ्चमीक इत्यर्थः। श्रु इत्येतस्मात् इति भावः। व्याख्याता वार्तिकार्थं कथयति वायौ वर्णे निवृत्ते च कर्तरि श्रुधातोर्घञित्यर्थः। रुदोरप् इत्यनेन अप् प्राप्तः भवति, तस्य अपः अपवादः। अतः कथयति व्याख्याता अबोपवादः इति। शारो वायुः कर्णे घञ्। कथयति शीर्यन्ते पर्णफलादीनि यैः
इति विग्रहः। येन इति वक्तव्यं वा इति। तदाह करणे घञ् इति शारः वायुः अपि भवति, शारो वर्णः अपि भवति। तद् घञ् परतः अचुण्यणितित्वेन वृद्धिः भवति, तावानेव विशेषः। अर्थगतविशेषस्तु अस्ति। चित्रीकरणमिह धात्वर्थः। चित्रीकरणमिति शीर्यन्ते चित्रीक्रियन्ते पटादयः अनेन इति भावः। अतः सः वर्णः शारः इत्युच्यते। ततः निव्रियते आव्रियते अनेन इति निवृत्तम् आवरणं बाहुलकात् करणे क्तः। तत्र नाम प्रकृते उदाहरणं तु शार् इत्येव अस्ति, परन्तु सूत्रे निवृत्ति इति शब्दः यः पठितः खलु तद्विषये तस्य अर्थं कथयन्नस्ति। न निव्रियते आव्रियते अनेन इति निवृत्तम् आवरणमित्युच्यते। प्रकृते वृधातोः क्तप्रत्ययः बाहुलकात् सिद्ध्यति। कृतो बहुलम् इति सिद्धान्तः पूर्वं कृतः वर्तते खलु। कृत्यलुटो बहुलम् इत्यत्र कृत्यलुटः इति ग्रहणापेक्षया कृतो बहुलम् इत्युच्यताम् इति पूर्वं पठितमासीत् खलु पूर्वकृदन्तप्रकरणे। बाहुलकात् क्तप्रत्ययः अत्र भवति करणे। नाम शारः आवरणार्थे अपि प्रयुज्यते इति भावः। तत्र प्रयोगः अग्रे वक्ष्यते कथयन्नस्ति इति। एवं खलु व्याख्याता किं कथयति, गौरिवेति गौरिव आकृतनीशारः प्रायेण शिशिरे कृशः अकृतप्रावरण इत्यर्थः। अग्रे च कथयति, प्रदक्षिणप्रसव्यगामिनां शाराणाम् इति वार्तिककारप्रयोगात् अक्षेष्वपि शारः इति भवति। अस्तु, तत् सः तु भिन्नः अर्थः अत्र वक्ष्यते। गौरिवेति कथयति, भाष्यस्थं श्लोकार्धं किम् इदं, गौरिवाकृतनीशारः प्रायेण शिशिरे कृशः आकृतप्रावरण इत्यर्थः। नाम अत्र नीशार इति प्रयोगः साध्यमानः वर्तते। नी पूर्वकात् श्रुधातोः घञ् सति नीशार इति कथयति। नीशार इत्यत्र उपसर्गस्य घञ् मनुष्यबहुलमिति दीर्घः। एवं खलु। अतः वस्तुतः प्रयोगः अयम् अस्ति। अत्र निवृत्तार्थसम्बद्धः अयं प्रयोगः। वस्तुतः अत्र गौरिव इति न, गौरीव इति। नैव तथा नास्ति, गौरिव इत्येव अस्ति मूले। गौः इव आकृतनीशारः, नाम गौः यथा तत्र वर्तते तद्वद् अयमपि आकृतनीशारः जातः वर्तते इति। अपि च तत्र उक्तं किमुक्तं, निव्रियते आव्रियते अनेन इति निवृत्तम् आवरणं। नाम निवृत्तं वर्तते यस्य आवरणम्। एवं खलु। नाम शिशिरकाले कृशः अयं जातः यः वर्तते सः नीशारः वर्तते इति भावः। इदं निवृत्तम् आवरणं कीदृशं तस्य निवृत्तं वर्तते तत्तु द्रष्टव्यं। नाम तस्य यः कृशः जातः वर्तते, नीशारः यः जातः वर्तते, सः गौः इव जातः वर्तते। तर्हि गावः किं शिशिरकाले कृशाः जायन्ते वा इति अपि एकं चिन्तनीयम् अत्र। अतः प्रयोगस्तु नीशार इत्येव वर्तते। भाष्यवाक्यं पुरस्कृत्य अत्र प्रयोगः प्रदत्तः वर्तते। उदाहरणम् उक्तम्, अर्थः यद्यपि स्पष्टतया उक्तः एव, अकृतप्रावरण इत्यर्थः इति। अकृतं प्रावरणं यस्य सः अकृतप्रावरणः, नाम आवरणेन रहितः वर्तते, कृशः वर्तते। तदावरणं तस्य शरीरे विद्यमानस्य मांसाधिक्यस्य वा अथवा तस्य वस्त्रादीनां वा इति किमपि अत्र द्रष्टव्यम्।
एवं अग्रे च कथयति प्रदक्षिणप्रसव्यगामिनां शाराणामिति वार्तिककारप्रयोगात् अक्षेष्वपि शारः इति भवति। व्याख्याता कथयति शारशब्दं साधयति प्रदक्षिणे इति वार्तिकप्रयोगादिति पञ्चमस्य द्वितीये अनुपदसर्वान्नायानयम् इति सूत्रभाष्ये स्थितमिदम्। एवं खलु नाम अत्र भाष्यस्य अस्यां पङ्क्तौ अयं शारशब्दः अक्षार्थे अपि प्रयुक्तः वर्तते, येन द्यूतक्रीडा क्रियते खलु। एवं खलु वार्तिकप्रयोगात् अक्षेष्वपि शारः इति प्रदक्षिणप्रसव्यगामिनां शाराणाम्। अतः प्रकृतवार्तिक अपादाने स्त्रिया नैव किं तद् श्रीवायुवर्णनिवृतेषु इत्यत्र त्रयः ये अर्थाः उक्ताः वायुः वर्णः निवृत्ताः इति। तत् अर्थत्रयात् भिन्ने अर्थे अतिरिक्ते अर्थे तत्र अक्षार्थे अपि अयं शब्दः भवति इति अर्थः। सम्यक् इति एतावान् विशेषः एतद्वार्तिकगतः भवति। अग्रिमं सूत्रमादाय अग्रे उपस्थिताः भविष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुणैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च उत्तरकृदन्तप्रकरणस्यास्य अस्माकं क्रमे चतुर्थ एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।